प्रथमोऽध्याय धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सव मामका पाण्डवश्चैव किम कुर्वत संजयवाच दृष्ट्वा तु पाण्डवानीकं दुर्योधनस्तदा आचार्योपसंगम्य राजा वचनमब्रवीत् पश्यैता पाण्डुपुत्रनामाचार्यमतिचमु व्यूढा द्रुपदपुत्रेण तव शिशेन धीमता अत्र श्रीरामयश्वासा भीमार्जुन समायुधि युयुधानो विराटस्य द्रुपदस्य मारत दृष्टकेतुष्कितानकाशी राज्यस्य वैरिवान् पुरुजितो कतिभोजस्य शेभेश्य नरपुङ्गव युधामनो च विक्रान्त उत्तमोजास्य वीर्यवान् सौभद्रस्य महाबाहु सर्वे शङ्कान् दद्मो पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि वेदारियत्नभस्य पृथिवीं चैव तुमुलो वेणुनाद्यान् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रां कपिध्वज प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डव हृषीकेशं तदा वाक्यमिदमाह महीपते अर्जुनवाच सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतान् सर्वेषां च महिषितान् उवाच पार्थ पश्येतान् समवेतान् कुरुनिति तत्र पार्थ पितॄन् पितामहान् आचार्यान् मातुलां पौत्रान् सखिस्तथा श्वशुरान् सुदशैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विषीदन्निनमब्रवीत् अर्जुनवाच दृष्ट्वेमं स्वजां कृष्णयुसमुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यते वैपटुष्य शरीरो मे रोमहर्षस्य जाते गाण्डीवद्रक्ष्यते हस्य तप चैव परिदयते न च शक्नोमि वक्तुं ब्रह्मदिव च मे मन निमित्तानि स पश्यामि